श्रीगणेशाय नमः वन्देवाङ्मनसातीतं निर्गुणं सगुणं गुरुं दत्तात्रेयमानन्द कन्दं भक्तेष्टपूरकं नमामि सततं दत्तम् औदुम्बरनिवासिनं यतीन्द्ररूपं च सदा निजानन्दप्रबोधनम् कृष्णाय भुवनेशानि विद्यानिधिस्तथा औदुम्बराः कल्पवृक्षाः सर्वतः सुखदाः सदा भक्तवृन्दान्तर्शनतः पुरुषार्थचतुष्टयं ददाति भगवान् भूमा सच्चिदानन्दविग्रहः जागर्तिगुप्तरूपेण धितः ब्रह्मवृन्दं ब्रह्मसुखं ददातिसमदृष्टितः कृष्णातृष्णा हरा यत्र सुखदा भुवनेश्वरी यत्र मोक्षधराड् दत् पादुका तान्नमाम्यहं पादुकारूपि अतिरा नरसिंहसरस्वती राजते राज राज श्री राजराजश्रीदत्तश्रीपादवल्लभः नमामि गुरुमूर्ति तं तापत्रय हरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदं करवीरस्थविभुदमूढपुत्रं विनिन्दितं छिन्नजिह्ं चक्रे तद्वन्मयि कृपाङ्कुरु इति श्रीवासुदेवानन्दसरस्वतीविरचितम् औदुम्बरपादुकास्तोत्रं सम्पूर्णम्